अथ षट्सप्ततितमः सर्गः। कम्पनादिवधः। प्रवृत्ते संकुले तस्मिन् घोरे वीरजनक्षये अंगदः कम्पनं वीरम् आससादरणोत्सुकः। प्रवृत्ते संकुले तस्मिन् घोरे वीरजनक्षये अंगदः कम्पनं वीरम् आससादरणोत्सुकः। आहूय सोऽङ्गदं कोपात् ताडयामास वेगितः गदया कम्पनः पूर्वं स चचाल वृषाहतः। ससंज्ञां प्राप्य तेजस्वी चिक्षेपशकरं गिरेः अर्दितश्च प्रहारेण कम्पनः पतितो भुवि। ततस्तु कम्पनं दृष्ट्वा शोणिताक्षो हतं रणे रथेनाभ्यपतत् क्षिप्रं तत्राङ्गदमभीतवत्। सोऽङ्गदं निशितैः बाणैः तदा विव्याधवेगितः शरीरधारणैः तीक्ष्णैः कालाग्निसमविग्रहैः क्षुरक्षुरप्रैर्नाराचैः वत्सदन्तैः शिलीमुखैः कर्णिशल्यविपाठैश्च बहुभिर्निशितैः शरैः अंगदः प्रतिविद्धाङ्गो वालिपुत्रः प्रतापवान् धनुरग्र्यं रथं बाणान् ममर्ध तरसा बली। शोणिताक्ष ततः क्षिप्रम् असि चर्म समाददे उत्पपात दिवं क्रुद्धो वेगवान् न विचारयन्। तं क्षिप्रतरमाप्लुत्य परामृश्याङ्गदो बली करेण तस्य तं खड्गं समाच्छिद्य नदाद च। तस्यां सपलके खड्गं निजघाना ततोऽङ्गदः यज्ञोपवीतवच्चैनं छिच्छेदकपिकुञ्जरः। तं प्रगृह्य महाखड्गं विनद्य च पुनः पुनः वालिपुत्रोऽभिदुद्राव रणशीर्षे परानरीन्। आयसीं तु गदावीरः प्रगृह्य कनकाङ्गदः शोणिताक्षः समाविध्य तमेवानुपपातः। प्रजङ्घसहितो वीरो यूपाक्षस्तु ततो बली रथेनाभिजयौ क्रुद्धो वालिपुत्रं महाबलम्। तयोर्मध्ये कपिश्रेष्ठः शोणिताक्षप्रजङ्घयोः विशाखयोर्मध्यगतः पूर्णचन्द्र इवाभवत्। अंगदं परिरक्षन्तौ मैन्दो द्विविध एव च तस्य तस्ततुरभ्यासे परस्परदिदृक्षया अभिपेतुर्महाकायाः प्रतियत्ता महाबलाः राक्षसा वानरान् रोषाद् असि चर्मगदाधराः। त्रयाणां वानरेन्द्राणां त्रिभिर्राक्षसपुङ्गवैः संसक्तानां महद्युद्धम् अभवद् रोमहर्षणम्। ते तु वृक्षान् समादाय सम्प्रचिक्षुपुराहवे खड्गेन प्रतिचिच्छेदां तान् प्रजङ्घो महाबलः। रथानश्वान् द्रुमैः शैलैः ते प्रचिक्षुपुराहवे शरोगैः प्रतिचिच्छेदां तान् यूपाक्षो निशाचरः। सृष्टान् द्विविधमैन्दाभ्यां द्रुमान् उत्पाट्य वीर्यवान् बभञ्जगदया मध्ये शोणिताक्षप्रतापवान्। उद्यम्य विपुलं खड्गं परमर्मान्निकृन्तनं
प्रजङ्घो वालिपुत्राय अभिदुद्राववेगितः तमभ्यासगतं दृष्ट्वा वानरेन्द्रो महाबलः आजघानाश्वकर्णेन ध्रुवेणातिबलस्तदा बाहुं चास्य सुनिस्त्रिंशम् आजघाना समुष्टिना वालिपुत्रस्य घातेन सपपाताक्षितावसिः तं दृष्ट्वा पतितं भूमौ खड्गमुत्पलसन्निभं मुष्टिं संवर्तयामास वज्रकल्पं महाबलः ललाटे स महावीर्यम् अंगदं वानरर्षभम् आजघाना महातेजाः समुहूर्तं चचालः ससंज्ञां प्राप्य तेजस्वी वालिपुत्रः प्रतापवान् प्रजङ्गस्य शिरः कायात् खड्गेनापातयत्क्षितौ स यूपाक्षोष्टुपूर्णाक्षः पितृव्ये निहते रणे अवरुह्य रथात् क्षिप्रं क्षीणेषु खड्गमाददे तमापतन्तं सम्प्रेक्ष्य यूपाक्षं दिविदस्त्वरन् आजगानो रसिक्रुद्धो जग्राह च बलाद् बली गृहीतं भ्रातरं दृष्ट्वा शोणिताक्षो महाबलः आजघाना गदाग्रेण वक्षसे द्विविधं ततः स गदाभिहतस्तेन चचाल च महाबलः उद्यतां च पुनस्तस्य जहारद्विविधो गदाम् एतस्मिन्नन्तरे वीरो मैन्दो वानरयोतपः यूपाक्षं ताडयामास तलेनो रसिवेद्यवान् तौ शोणिताक्षयूपाक्षौ प्लवङ्गाभ्यां तरस्विनौ चक्रतुः समरे तीव्रम् आकर्षोत्पाटनं वृषम् द्विविधः शोणिताक्षन्तो विददारा नखै मुखे निप्पिपेश च वेगेन खिता वा विद्य वीर्यवान् यूपाक्षमपि संक्रुद्धो मैन्दो वानरयोतपः पीडयामास बाहुभ्यां स पपाता हतक्षितौ हतप्रवीरा व्यथिता राक्षसेन्द्रचमूस्तदा जगामाभिमुखी सा तु कुम्भकर्णसुतो यतः आपतन्तीं च वेगेन कुम्भस्तां सान्त्वयच्चमूम् अतोत्कृष्टं महावीर्यैर्लब्धलक्षैः प्लवङ्गमयैः निपातितमहावीरां दृष्ट्वा रक्षश्चमूं ततः कुम्भः प्रचक्रे तेजस्वी रणे कर्मसु दुष्करम् स धनुर्धन्विनां श्रेष्ठः प्रगृह्य सुसमाहितः मुमोचाशी विषप्रख्यान् शरान् देहविदारणान् तस्य तच्छुशुभे भूयः सशरं धनुरुत्तमं विद्युदैरावतार्चिष्मत् द्वितीयेन्द्रधनुर्यथा आकर्णाकृष्टमुक्तेन जघानद्विविधं तदा तेन हाटकपुङ्खेन पत्रिणा पत्रवाससाम् सहसाभिहतस्तेन विप्रमुक्तपदः स्फुरन् निपपाताद्रिकूटाभो विह्वलः पवगोत्तमः मैन्दस्तु भ्रातरं दृष्ट्वा भग्नं तत्र महाहवे अभिदुद्राववेगेन प्रगृह्य महतीं शिलां तां शिलां तु प्रचिक्षेप राक्षसाय महाबलः बिभेदतां शिलां कुम्भः
प्रसन्नैः पञ्चभिक्षरैः सन्धाय चान्यं सुमुखं शरमाशीविशोपमम् आजघाना महातेजां वक्षसे द्विविधाग्रजम् स तु तेन प्रहारेण मैन्दो वानरयोतपः मर्मण्यभिहतस्तेन पपात भुविमूर्छितः अंगदो मातुलौ दृष्ट्वा पतितौ तो महाबलौ अभिदुद्राववेगेन कुम्भमुद्यतमार्मुकम् तमापतन्तं विव्याध कुम्भः पञ्चभिरायसैः त्रिभिश्चान्यैः क्षितैः बाणैः मातङ्गमिव तोमरैः सोऽङ्गदं विविधैर्बाणैः कुम्भो विव्याधवीर्यवान् अकुण्ठधारैर्निशितैस्तीक्ष्णैः कनकभूषणैः अंगदः प्रतिविद्धांगो वालिपुत्रो न कम्पते शिलापादपवर्षाणि तस्य मूर्ध्नि बबर्षः स प्रचिच्छेदतान् सर्वान् बिभेद च पुनः शिलाः कुम्भकर्णात्मजः श्रीमान् वालिपुत्रसमीरितान् आपतन्तं च सम्प्रेक्ष्य कुम्भो वानरयोतपम् भ्रुवोर्विव्याधकाणाभ्याम् उल्काभ्यामिव कुञ्जरम् तस्य शुस्रावरुधिरं पिहिते चास्य लोचने अंगदः पाणिना नेत्रे पिधाय रुधिरोक्षिते सालमासन्नमेकेन परिजग्राह पाणिना सम्पीड्य चोरसि स्कन्दं करेणाभिनिवेश्य च किञ्चिदभ्यवनं यैनम् उन्ममाथा यथा गजः तमिन्द्रकेतुप्रतिमं वृक्षं मन्दरसन्निभं समुत्सृजन्तं वेगेन पश्यतां सर्वरक्षसां स बिभेदशितैः बाणैः सप्तभिः कायभेदनैः अंगदो विव्यथे भीक्ष्णं ननाद च मुमोह च अंगदं व्यथितं दृष्ट्वा सीदन्तमिव सागरे दुरासदं हरिश्रेष्ठं रामायान्ये निवेदयन् रामस्तु व्यथितं श्रुत्वा वालिपुत्रं ऋणाजिरे व्याधिदेश हरिश्रेष्ठान् जाम्बुवत् प्रमुखांस्ततः ते तु वानरशार्दूलाः श्रुत्वा रामस्य शासनम् अभिपेतुः सुसंक्रुद्धोः कुम्भमुद्यतकार्मुकम् ततो द्रुमशिलाहस्ताः कोपसंरक्तलोचनाः रिरक्षिषन्तोऽभ्यपतन् अंगदं वानरर्षभोः जाम्बुवांश्च सुषेणश्च वेगदर्शी च वानरः कुम्भकर्णात्मजं वीरं क्रुद्धाः समभिदुद्रुवुः समीक्षापततस्तांस्तु वानरेन्द्रान् महाबलान् आववारशरौघेण नगे देवजलाशयं तस्य बाणपथं प्राप्य न शेकोरतिवर्तितुम् वानरेन्द्रा महात्मानो वेलाभिव महोदधिः तां तु दृष्ट्वा हरिगणान् शरभिष्टिभिरर्दितान् अंगदं पृष्ठतः कृत्वा भ्रातृजं प्लवगेश्वरः अभिपुत्राववेगेन सुग्रीवः कुम्भमाहवे शैलसाधुचरहं नागं वेगवार्णिवकेसरी उत्पाट्य च महाशैलान् अश्वकर्णान् धन्वान् बहून्
अन्यान् च विविधान् वृक्षान् चिक्षेप च महाबलः तां छादयन्तीम् आकाशं वृक्षवृष्टिं दुरासदम् कुम्भकर्णात्मजः शीघ्रं चिच्छेदनिशितैः शरैः अभिप्लक्षेण तीव्रेण कुम्भेन निशितैः शरैः आचितास्ते ध्रुमारेजुः यथा घोराः क्षतग्नयः द्रुमवर्षन्तु तच्छिन्नं दृष्ट्वा कुम्भेन वीर्यवान् वानराधिपतिः श्रीमान् महासत्त्वो न विव्यथे निर्भिद्यमानः सहसा सहमानश्च तान् शरान् कुम्भस्थधनुराक्षिप्य बभञ्जेन्द्रधनुष्प्रभम् अवप्लुत्य ततः शीघ्रं कृत्वा कर्म सुदुष्करम् अब्रवीत् कुपितः कुम्भं भग्नशृङ्गमिवद्विपम् निकुम्भाग्रजा वीर्यं ते बाणवेगवदद्भुतम् सन्नतिश्च प्रभावश्च तव वा रावणस्य वा प्रह्लादबलिवृत्रघ्न कुबेरवर्णोपमाम् एकस्त्वमनुजातोऽसि पितरं बलवृत्ततः त्वामेवैकं महाबाहुं चापहस्तमरिन्दमम् त्रिदशा नातिवर्तन्ते जितेन्द्रियविवाधन्यः विक्रमस्व महाबुद्धे कर्माणि मम पश्यतः वरदानात् पितृव्यस्ते सहते देवदानवान् कुम्भकर्णस्तु वीर्येण सहते च सुरासुरान् धनुषेन्द्रजितस्तुल्यः प्रतापे रावणस्य चाम् त्वमद्य रक्षसां लोके श्रेष्ठोऽसि बलवीर्यतः महाविमर्दं समरे मया सह तवाद्भुतम् अद्य भूतानि पश्यन्तु शक्रशम्बर्योरिवाम् कृतमप्रतिमं कर्म दर्शितं चास्त्रकौशलं पातिता हरिवीराश्च त्वया वै भीमविक्रमोऽहम् उपालम्भभयाच्चापि नासि वीरमया हतः कृतकर्मपरिश्रान्तो विश्रान्तः पश्य मे बलम् तेन सुग्रीववाक्येन सावमानेन मानितः अग्नेराज्याहुतस्येव तेजस्तस्याभ्यवर्धताम् ततः कुम्भस्तु सुग्रीवं बाहुभ्यां जगृहे तदा गजाविभाषितमदो निःश्वसन्तो मुहुर्मुहुः अन्योन्यगात्रग्रथितौ कर्षन्तावितरेतरम् विधूमां मुखतोज्ज्वालां विसृजन्तौ परिश्रमात् तयोः पादाभिघाताश्च निमग्ना चाभवन्मखी व्याघोर्निततरङ्गच्च चुक्षुभे वरुणालयः ततः कुम्भं समुत्क्षिप्य सुग्रीवो लवणाम्भसि पातयामास वेगेन दर्शयन्नुददे स्थलम् ततः कुम्भनिपातेन जलराशेः समुत्थितः विन्द्यमन्दरसङ्काशो विषसर्पसमन्ततः ततः कुम्भः समुत्पत्य सुग्रीवमभिपत्य चाम् आजघानोरसि क्रुद्धो वज्रवेगेन मुष्टिनां तस्य वर्म च पुष्पोटां बहुशुस्रावशोणितं स च मुष्टिर्महावेगः प्रतिजज्ञे स्थिमण्डले तदा वेगेन तत्रासीत् तेजः प्रज्वलितं मुहुः
वज्रनिष्पेषसञ्जातां ज्वालामेरौ यथा गिरौ स तत्राभिहतस्तेन सुग्रीवो वानरर्षभः मुष्टिं संवर्तयामास वज्रकल्पं महाबलः अर्चिः सहस्रविकचं रविमण्डलसप्रभं समुष्टिं पातयामास कुम्भस्योरसि वीर्यवान् स तु तेन प्रहारेण विह्वलो वृषताडितः निपपात तदा कुम्भो गतार्चिरिव पावकः मुष्टिना विहतस्तेन निपपाताशुराक्षसः लोहिताङ्ग इवाकाशात् दीप्तरश्मिर्यदृच्छया कुम्भस्य पततो रूपं भग्नस्योरसि मुष्टिना बभौ रुद्राभिपन्नस्य यथा रूपं गवां पतेः तस्मिन् हते भीमपराक्रमेण प्लवङ्गमानां वृषभेण युद्धे महिषशैला सवना च चालां भयं च रक्षांस्यधिकं विवेशा तस्मिन् हते भीमपराक्रमेण प्लवङ्गमानां वृषभेण युद्धे महिषशैला सवना च चालां भयं च रक्षांस्यधिकं विवेशा इति श्रीमद् रामायणे युद्धकाण्डे षट्सप्ततितमः सर्गः श्रीसीतालक्ष्मणभरतशत्रुघ्नानुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।